श्री श्रीधन्वन्तरि महामन्त्र ध्यानम् अच्युतानन्तगोविन्द विष्णो नारायणामृता रोगान्मे नाशया शेषानाशु धन्वन्तरे हरे आरोग्यं दीर्घमायुष्यं बलं तेजोधियं श्रियं स्वभक्तेभ्योऽनुगृह्णन्तं वन्दे धन्वन्तरिं हरिम् धन्वन्तरेरिमम् श्लोकम् भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् मन्त्रम् ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरी प्रचोदयात् तारकमन्त्र ॐ धं धन्वन्तरये नमः ध्यानम् शङ्खं चक्रम् जलौकाम् दधदमृतघटं चारुदोर्भिश्चतुर्भिः सूक्ष्मस्वच्छाति भोजनेत्रं। कालाम्भोधोज्ज्वलाङ्गम् कटितटविलसच्चारुपीताम्बराढ्यम् वन्दे धन्वन्तरिम् तम् निखिलगधवनप्रौढदावाग्निलीलम् मन्त्रम् ॐ नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय त्रैलोक्यपतये त्रैलोक्य क्यनिधये श्रीमहाविष्णुस्वरूप श्री धन्वन्तरीस्वरूप श्रीश्रीश्री औषधचक्रनारायण श्री श्री स्वाहा